नमोस्तु। संस्कृत संवर्धन कार्ये सिद्धाय संस्कृत वार्तावली प्रकल्प पर्यवेक्षणाय उपस्थितानां भवतां समेषामपि स्वागतमस्तु। अहमस्मि अत्र उपस्थितः गवीश द्विवेदी। इयमहमस्मि उपस्थिता लता वशिष्ठः। लते, भारतीय ज्ञानेन आप्लाविता भारतीया संस्कृतिः संगम प्रवाह इव प्रत्यहनि प्रवहति। यत्र ज्ञानसम्भृतं सनातन साहित्यं सर्वतः सर्वेषु चैव नवतां सिञ्चति। समीचीनं। यथा सनातन साहित्यं संसारे सततं नवतां सिञ्चति, तथैव संस्कृतेन सिक्तः वार्तावलीति कार्यक्रमः अपि प्रतिसप्ताहं नवविचारैः नवक्रियाभिः वा समीक्षकान् सिञ्चति। अस्तु, अद्यतने कार्यक्रमारम्भे सुभाषितं दर्शकेषु कथं नवतां समादधाति इति अधुना जानीमः। न च शत्रुरवध्येयो दुर्बलोऽपि बलीयसा अल्पोऽपि दहत्यग्निर्विषमल्पं हीनस्ते च। बलवान व्यक्ति को दुर्बल शत्रु तक की भी उपेक्षा नहीं करनी चाहिए। थोड़ी सी आग भी जलाने में सक्षम होती है, थोड़ा सा विष भी मृत्यु का कारण बन जाता है। A strong person should never underestimate even a weak enemy. A small flame can cause a fire, and a little poison can lead to death. सम्यक् प्रबोधितं सुभाषितेन समग्र ज्ञानेन सुखत्व अनुभव प्रदायकः सुखकार्याचार प्रसारकः एव अस्ति अस्माकम् अग्रिमः प्रवाहि वार्ता प्रभागः। यत्र प्रतिपलं परिवर्तमाने संसारे प्रतिपलं चरद्भिः किं नवम् आचर्यते इति संकलिताभिः घटनाभिः ज्ञायते अस्माभिः। तावत् प्रस्तूयन्ते साम्प्रतं प्रवाहि वार्ताः। प्रधानमंत्री नरेंद्र मोदी पंचदेशानां यात्रायाः तृतीये चरणे अर्जेंटीनादेशं सम्प्राप्तवान्, यत्र असौ उत्साहभरितं भारतीयं समुदायं सम्मिलितवान्। तावत् यात्राक्रमस्य द्वितीये चरणे प्रधानमंत्री त्रिनिदाद टोबैगो इत्येतस्य देशस्य प्रधानमंत्री पदासीनया कमला परसाद बिसरेर इत्यनया समं प्रतिनिधिमण्डलस्तरीयां वार्तां समाचरितवान्। अत्रान्तरे द्वयोः देशयोः मध्ये 6 सन्धिपत्राणि अपि हस्ताक्षरितं गतानि। विदेश यात्रायाः प्रथमे चरणे प्रधानमंत्री घानादेशस्य यात्रां कृतवान्, यत्र उभयोः देशयोः मध्ये विभिन्नानि क्षेत्राणि समेत्य आयुर्वेद पुरस्करणार्थम् आयुष घाना पारंपरिक चिकित्सा संस्थानयोः मिथः सहमति ज्ञापनपत्रेषु हस्ताक्षराणि अभवन्। प्रधानमंत्री मोदी तत्र घानादेशस्य ऑफिस ऑफ द स्टार ऑफ द घाना इत्याख्येन प्रतिष्ठितेन पुरस्कारेण अपि सम्मानितः सञ्जातः। राष्ट्रपति पदासीना द्रौपदी मुर्मु उत्तरप्रदेशस्य गोरखपुरनगरे महायोगी गोरखनाथ विश्वविद्यालये निर्मितस्य सभागारस्य शैक्षणिक प्रखण्डस्य अथ पञ्चकर्मकेन्द्रस्य उद्घाटनं कृतवती। संयुक्त राज्य अमेरिका देशस्य प्रवासक्रमे विदेशमन्त्री डॉक्टर एस जयशंकर क्वाड सम्मेलने स्वसमकक्षीयैः रक्षा विदेशमन्त्रिभिः सह रक्षा वाणिज्य सुरक्षादिषु महत्वपूर्ण विषयेषु विचारं समाचर्य आतंकवादस्य सर्वाणि रूपाणि निन्दितवान्। क्वाड सम्मेलनात् पृथक् एस जयशंकरः संयुक्त राष्ट्र मुख्यालये एकां प्रदर्शनीमपि उद्घाटितवान्। केन्द्रीय पर्यटन संस्कृति मंत्री गजेन्द्र सिंह शेखावतः प्रोफेसर वरुण गुलाटी इत्यनेन विरचितस्य हिंदू थॉट इत्याख्यस्य पुस्तकस्य विमोचनं कृतवान्। दिल्ली विश्वविद्यालये आयोजिते पुस्तक विमोचन कार्यक्रमे गजेन्द्र सिंह शेखावतः भारतीय संस्कृतिम् आलक्ष्य उक्तवान् यत् अस्माकं ऋषयः अस्मान् वेदैः सह संयोजितवन्तः इति। रशिया देशस्य कैलिनिंग्राड इत्यत्र समायोजिते एकस्मिन् समारोहे आईएनएस तमाल इत्याख्य योद्धरिपोतः भारत रशिया देशयोः रक्षाधिकारिणाम् उपस्थितौ भारतीय नौसेनायाम् आधिकारिकरूपेण सम्मिलितः। आधुनिक सुविधा सम्मिलितस्य तमालाख्यस्य योद्धरिपोतस्य एतस्य नाम राज्ञः इन्द्रस्य युद्धे प्रयुक्तेन पौराणिक खड्गेन प्रेरितमस्ति। संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येतस्य हस्ताक्षरणानन्तरं वन बिग ब्यूटिफुल इत्याख्यं विधेयकं विधित्वेन घोषितम्। उक्तविधेः प्रवर्तनेन करविषये सहायता प्राशासनिक व्ययेषु च लाभः भविष्यति। जुलाई मासस्य 3 दिनाङ्कतः समारब्धायै अमरनाथ यात्रायै श्रद्धालूनां समूहः सोत्साहं सश्रद्धं च हिमाच्छादितस्य भगवतः स्वरूपविशेषस्य दर्शनार्थम् अनुक्रमं यात्रां समाचरति। वीक्षकाः, यथा प्रवाहि वार्ताः संसारे प्रतिदिनं समाचर्यमाणानां
घटनाक्रमाणां प्रवाहं प्रकाशयन्ति तथैव संस्कृत जगति समाचार्यमाणानां घटनाक्रमाणां प्रवाहं प्रकर्षेण प्रकाशयन्ति वृत्तविशेषे प्रकाशं प्राप्यमाणाः वृत्तविशेषाः। तावत् कार्यक्रमस्य वृत्तविशेष प्रस्तुतिक्रमे साम्प्रतं संस्कृतसमाजेन सद्यः समायोजितेन विश्व संस्कृत सम्मेलनेन सम्बद्धः वृत्तविशेषः प्रस्तूयते। अखिल जगति संसरति संस्कृतम् अहर्निशम् आधुनिके अपि युगे नूनम् तावद् अधिविश्वं संस्कृतं सारयितुं किं वा प्रसारयितुं सर्वथा हि प्रशस्यते विश्व संस्कृत सम्मेलन रूपं विशेषायोजनम्। अचिरादेव 5 दिवसीयं 19 विश्व संस्कृत सम्मेलनं नेपालदेशस्य राजधान्यां काठमाण्डू नगर्यां सोत्साहं समायोजितम्। अस्याः भाषायाः अभिवृद्धये परित्राणाय च गम्भीरपर्यालोचनेन जागरूकैः भाव्यम्। यत्र न केवलं ज्ञानपरम्परा परिपोषकाणां शोधपत्राणां प्रस्तुतयः एव जाताः प्रत्युत धुरन्धराणां शास्त्रपण्डितानां प्रातिभप्रदर्शनमपि सर्वैः साक्षात्कृतम्। महिलान्विता वाक्यार्थसभा तावत् नूनमेतस्यां दिशि चेतः समाकर्षकं नवदिशा निर्धारकं च असिद्ध्यत्। अष्टावधान कविगोष्ठी नाटक संगीतादि प्रस्तुतिभिः अपि अवश्यं संस्कृतस्य समृद्धा सम्पत् सर्वैः अक्षिसात् कृता। वस्तुतः विश्व संस्कृत सम्मेलनस्य यथायुगम् आयोजन वैशिष्ट्यानि तु नूनम् अधिकाधिकानि एव आलक्षितानि अत्र। कृत्रिमी बौद्धिकता कथं प्रचलति एतत् सर्वमपि अत्र चिन्त्यते संस्कृतज्ञैः। जटिलरोगाणाम् आयुर्वेददृशा चिन्तयितुमपि सत्राणि आयोज्यन्ते, विशेषसत्राणि। भारतीयाः भारतीयोपमहाद्वीपीयाः च संस्कृतं प्रति सर्वथा प्रीताः भवन्ति एव। परं वैश्विक संस्कृत सम्मेलन समायोजनादिषु वैदेशिकानां संस्कृतं प्रति श्रद्धातिशयावगमनं संस्कृतप्रियान् नूनम् आह्लादयितुं क्षमम्। Studying various shastras like Ayurveda, Shastriya Sangeeta, Jyotisham, various things. And through that also learning Sanskrit. So through that the love for Sanskrit is just continually blossoming, and it's an amazing thing. नमो नमः, अहं जी अस्मि। अहं संस्कृतं भाषा पठामि। अहं चिन्नात् आगच्छामि। My specification is a Chitrakavyam and different intellectual quests of ancient India. एवं हि संस्कृत प्रेम साम्प्रतिकं जगत् इतोपि अधिकम् उपकुर्यात्, येन यथायुगं युद्धाद्यवरोधकं शान्ति संप्रसारकं सत् अधिकाधिकं प्रासंगिकं भवेत् संस्कृतं। तदर्थमत्र विचार विशेषः ख्यापितः जातः। युद्धं त्यजत स्पर्धां त्यजत, युद्धं त्यजत स्पर्धां त्यजत, त्यजत परेषु अक्रमम् आक्रमणम्, त्यजत परेषु अक्रमम् आक्रमणम्। जननी पृथिवी कामदुघास्ते, जननी पृथिवी कामदुघास्ते, जनको देवः सकलदयालुः, जनको देवः सकलदयालुः। दाम्यत दत्त दयध्वं, दाम्यत दत्त दयध्वं जनताः श्रेयो भूयात् सकलजनानां, श्रेयो भूयात् सकलजनानां। संस्कृतसम्मेलनेऽस्मिन् अनेके विषयाः विचारणीयाः इति कार्यक्रमं दृष्ट्वा सुष्ठु ज्ञायते। नूनं विश्व संस्कृत सम्मेलनानां समायोजनौचित्यम् अनंत ज्ञानस्य अवाप्त्या प्रसृत्या च सह ईदृशैः भावसहकृतैः व्यवहारैः एव सार्वकालिकं सिद्ध्येत्, येन सर्वथा प्रवाहमयी भवेत् निखिले जगति एषा संस्कृतगंगा।
एकोनविंशस्य विश्वसंस्कृतसम्मेलनस्य समायोजनं नेपालदेशस्य राजधान्यां काठमाण्डूनगर्यां भव्यतया सम्पन्नम् अभवत्। इतः एव एतस्य तथ्यस्य अपि उद्घोषणा जाता यत् अग्रिमस्य नाम विंशस्य विश्वसंस्कृतसम्मेलनस्य आयोजनं भारते स्यात्। तत्र दृश्याङ्कनकारेण नवीनकुमारेण सह अहं नारायणदत्तमिश्रः नेपालदेशस्य राजधानीतः काठमाण्डूनगरतः DD न्यूज़ इत्येतदर्थम्। भव्यं संस्कृतसम्मेलनपरं वृत्तविशेषम् अवलोक्य संस्कृतमानसानां क्रियाशीलता भवति सविशेषं समुपस्थापिता। अत्र संस्कृतप्रकर्षकार्ये सम्पूर्णे अपि विश्वे सन्ति संलग्नाः अनेके संस्कृतमानसाः अथ संस्कृतसाधकाः विद्वांसः। एतेषु एव संस्कृतसाधकेषु विद्वत्सु अन्यतमः अस्ति ऑस्ट्रेलिया देशवास्तव्यः प्रोफेसर मैकॉमस टेलर इत्येषः। नमः दर्शकेभ्यः। अद्य अस्माभिः सह राजते कश्चन विशिष्टः अतिथिः, यः अन्ताराष्ट्रीय संस्कृताध्ययनसमवायस्य तत्र महासचिवः अस्ति अथ ऑस्ट्रेलियन नेशनल यूनिवर्सिटी इत्यस्य अपि आचार्यः अस्ति मैकॉमस टेलर वर्यः। महोदय नमो नमः, वार्तावल्यां स्वागतम्। नमो नमः, कोटिशः धन्यवादः। अहं भवता आलापं करिष्यामि, शोभनं भवेत्। अस्तु, बहुशः धन्यवादः। वयमपि तत्र संवादाय नाम हृष्टाः। महोदय, मम प्रथमः प्रश्नः यत् नेपाले काठमाण्डूनगरे विश्वसंस्कृतसम्मेलनं नाम इदानीम् आयोज्यमानम्, अत्र किं वैशिष्ट्यमस्ति? अत्र विश्वसंस्कृतसम्मेलनदृष्ट्या एतस्य नाम क्रमस्य 49 क्रमस्य किं वैशिष्ट्यम्? अतीव शोभनम्। एतत् विश्वसंस्कृतसम्मेलनं नेपालदेशे प्रचलति। नेपालदेशः ज्ञानभूमिः, शान्तिभूमिः अपि अतीव शोभनम्। अत्र बहवः विद्वांसः, बहवः आचार्याः, पण्डिताः च, शोधकारकाः च सर्वे भिन्नेभ्यः देशेभ्यः अत्र आगताः। तेषां प्रवचनानि श्रुतवान्, तैः सह आलापं कृतवान्। अतीव शोभनं, मह्यम् अतीव रोचते। अस्तु महोदय, अन्ताराष्ट्रीय संस्कृताध्ययनसमवायस्य महासचिवरूपेण भवान् कार्यं करोति। तावत् अहम् एतस्य पदस्य कृते नाम भवदीयं किं दायित्वमस्ति? संस्कृतं कथम् इतोपि अग्रे संसारे तदर्थं किं किं चिन्तनमस्ति? अहं भवन्मुखात् ज्ञातुकामः। क्षम्यताम्, इदानीम् अहम् आङ्ग्लभाषां वदामि। धन्यवादः। So, as the Secretary General of the International Association of Sanskrit Studies, I'm responsible for the smooth running of our association. So, the goal of the association is to promote Sanskrit studies worldwide, to support scholars in their scholarship, in their endeavours, to bring scholars together, to support students of Sanskrit in any way we can. And up until this point, our chief responsibility has been to ensure that the World Sanskrit Conference is held every 3 years, is held smoothly and efficiently. संस्कृत सम्मेलनं तु ऑस्ट्रेलिया नगरे अभवत्, परन्तु दौर्भाग्यात् कोरोना कारणात् वा नाम अन्तर्जालमाध्यमेन अध्यन्तर्जालमेव सर्वं सम्पन्नं। तत्र बहु काठिन्यमपि अनुभूतं स्यात् यत् कथम् आयोजनम् एतस्य नाम भवेत्। क्वचित् तु संशयः एव आसीत् यत् न भवेत्, न भविष्यति इति। तर्हि तस्य नाम समायोजकरूपेण भवतः कः अनुभवः आसीत् तस्मिन् क्रमे? कठिनम् आसीत्। एतत् सम्मेलनम् विश्वजालं प्राचलत्, किन्तु सर्वे जनाः मुखेन सम्मेलनं कर्तुम् इच्छन्ति, श्रेयः भवति, किन्तु तस्मिन्
काले न शक्यते स्म केवलम अधिविश्वजालम् अध्यन्तर्जालम् तत्र कति शोधपत्राणि आसन् आहत्य कति नाम शोधपत्राणां वाचनं तत्र जातम् अत्र न तत्र ऑस्ट्रेलिया देशे चतुर्शतम् आसीत् एवं महोदय भवान् ऑस्ट्रेलिया देशे एव पाठयति ऑस्ट्रेलियन् नेशनल यूनिवर्सिटी इत्यत्र कैनबरा नगरे भवान् पाठयति तत्र नाम कति छात्राः नाम संस्कृतम् अथवा संस्कृताध्ययनं परोक्षरूपेण कुर्वन्ति इदानीम् अस्माकं विश्वविद्यालये 20 छात्राः संस्कृतं पठन्ति प्रथमवर्गे प्रायशः व्याकरणं पाठयामि द्वितीये वर्षे नालोपख्यानं महाभारतस्य नालोपख्यानं ज्ञातं वा शोभनम् अतः परं श्रीमद्भगवद्गीताम् अपि पाठयामि द्वितीये वर्गे तृतीये वर्गे कालिदासस्य अभिज्ञानशाकुन्तलं मेघदूतं च पाठयामि अस्तु चतुर्थे वर्गे प्रायशः किञ्चित् ऋग्वेदम् अपि पाठयामि कथनमस्ति किन्तु मन्दं पाठयामि अतः परम् अपि बौद्धधर्मस्य शास्त्रं पाठयामि अश्वघोष आचार्येण लिखितं बुद्धचरितं पाठयामि शोभनं शास्त्रं शोधकर्मणि अपि तत्रत्याः छात्राः भवेयुः नाम आम् एकः छात्रः मधोः विषये मधुरस्य विषये शोधकार्यम् अकरोत् एवम् आङ्ग्लभाषायां yes so sweetness and honey वेदेषु एवम् अस्तु भवान् तत्र शोधनिर्देशकः आसीत् आसम् इदानीं शोधकार्यं सम्पन्नं समापनम् एवं तर्हि वस्तुतः ऑस्ट्रेलिया देशे अन्येषु अपि विश्वविद्यालयेषु संस्कृतपाठनं जायते नाम यथा किञ्चित् एव सिड्नी विश्वविद्यालये केवलं एकवर्षं संस्कृतपठनं वर्तते अतः परं ते छात्राः सर्वे अस्माकं विश्वविद्यालयम् आगच्छन्ति आयुर्वेदस्य आचार्यः तत्र नाम सुश्रुतः यथा आचार्यः चरकः आचार्यः जीवकः तथैव आचार्यः सुश्रुतः अहं ज्ञातुकामः यत् वस्तुतः भारतीयेषु विश्वविद्यालयेषु प्रायशः नाम ईदृशानाम् आचार्याणां मूर्तयः तथा न भवन्ति परन्तु ऑस्ट्रेलिया देशे अस्ति महदाश्चर्यकरम् एतत् नाम भारतीयेभ्यः स्यात् अहं ज्ञातुकामः यत् तत्र किम् उद्देश्यम् एतस्य कृते अपि तत्र आयुर्वेदस्य अध्यापनं विशेषरीत्या भवति आम् भवति किन्तु कैनबरा नगरे न भवति अन्येषु नगरेषु भवति इति मया श्रुतं महोदय भवता तु नाम संस्कृताध्ययनं विहितम् अनेकानि पुस्तकानि अपि लिखितानि स्युः भवता किं विधानि पुस्तकानि लिखितानि भवता शोधकार्यं कस्मिन् विषये भवत्कम् आम् अहं पुस्तकत्रयं लिखितवान् एवं प्रथमं पुस्तकं पञ्चतन्त्रस्य विषये लिखितम् अस्तु द्वितीयं पुस्तकं भागवतसप्ताहस्य विषये लिखितं भागवतसप्ताहम् सप्ताहः नाम तत्र कथावचनम् एवं तृतीयं पुस्तकं विष्णुपुराणस्य अनुवादम् आङ्ग्लो भाषाया सम्पूर्णस्य 5 वर्षाणि एवं महोदय वस्तुतः संस्कृतस्य प्रचाराय नाम अनेके उपायाः नाम प्रवर्त्यन्ते न केवलं शोधपत्राणां पाठनम् अपि तु अनेके अन्ये अपि उपायाः सन्ति यथा क्रीडा नाम यथा क्रिकेट् क्रीडा भारते अपि प्रसिद्धा ऑस्ट्रेलिया देशे तु राष्ट्रीया अति प्रसिद्धा नाम वस्तुतः भारते यदा संस्कृतप्रसारः नाम इष्यते तदानीं कथ्यते यत् क्रिकेट् क्रीडायाः निरूपणं विवरणं संस्कृतमाध्यमेन स्यात् मया श्रुतं बहुशः भवति एव एषु दिवसेषु
अपि तत्र ऑस्ट्रेलिया देशे अपि कदाचित् भवेत्, यतोहि तत्र तु राष्ट्रियक्रीडा। भवादृशः संस्कृताचार्यः तत्र प्रायशः भवेत्, किन्तु देवाः जानन्ति अतीव कठिनं भविष्यति इति मे मतिः। एवं वा? अस्तु, भवादृशः संस्कृतवक्तारः नाम निकटभविष्ये भवितुम् अर्हाः भवदीयाः शोधछात्राः, छात्राः, अन्ये वा संस्कृतानुरागिणः एवं? अहं चिन्तयामि यत् ऑस्ट्रेलियादेशे केवलम् एकः संस्कृतवक्ता भवति। एकः एव अहम् एव। अस्तु, तर्हि नाम इतोपि अन्तिमः प्रश्नः, यत् विश्वसंस्कृतसम्मेलनम् अग्रिमं कदा भवेत्, कुत्र भवति वा? यतोहि महासचिवरूपेण भवान् जानीयात् यत् क्व भवति, क्व भवेत् अग्रिमे क्रमे, अतः तस्य वैशिष्ट्यं किं भवेत्? अतः परं विश्व संस्कृत सम्मेलनं मुम्बै नगरे भविष्यति। एवं, अस्तु, तत्र किमपि नूतनं प्रयोज्यते, किमपि नूतनं, यथा केवलं सत्राणि एव, शोधपत्राणि वा? इदानीं न। इदानीं विचारपथे सर्वम्। अस्तु महोदय, बहुशः धन्यवादाः अत्र भवता नाम वार्तावल्यै संस्कृतप्रसारार्थम् अत्र भवता समयः प्रदत्तः, तदर्थं भवते धन्यवादाः। कोटिशः धन्यवादाः। पुनर्दर्शनाय नमामि। अद्भुतः संवादः। संस्कृतविषये अतिथिवर्येण प्रकाशिताः विचाराः नूनं हि सन्ति ज्ञानप्रकाशकाः। अस्तु, समीक्षकाः कार्यक्रमे अग्रे सरन्तः साम्प्रतं संस्कृतसङ्गीतनिर्झरीक्रमं प्रस्तुमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नो षण्मुखः प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। वीक्षकाः, संस्कृतसङ्गीतप्रवाहे मनः रमते, परं प्रवाहयुतः कालः साम्प्रतं कार्यक्रमे विरामं सङ्केतयति। तावत् अग्रिमाङ्कसज्जतायै प्रयाणं कुर्वन्तः वयं कार्यक्रमस्य विषये विचारप्रेषणाय भवतः सर्वान् निवेदयामः। सहैव साम्प्रतम् अद्यतनाङ्कावसानं घोषयामः। तावत् स्वस्ति पन्था मनुचरेम सूर्या चन्द्रमसाविव पुनर्ददताग्नता जानता सङ्गमे महि। नमो नमः। पुराणालयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्।